यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णा जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने। यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णा जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने। यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णा जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने। यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णा जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं
शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु। केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु। केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु। केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय
नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्यस तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्यस तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्यस तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशो नीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय
श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च यः पुरा नष्टराज्याय नलाय प्रददो किल स्वप्ने तस्मै निजं राज्यं स्वमे सौरिः प्रसीदतु केशनीलाञ्जनं प्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमो अर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भवे सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय ते तद्वं शुद्धबुद्धिप्रदायिने यः एभिर्नामाभिस्तौति तस्य तुष्टो ददात्य स तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः नमस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते बभूरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च